कुम्भोद्भूतिः संभृतक्रोधभारः कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्ति धन्यं हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्ति धन्यम्. Now again let us repeat. कुम्भोद्भूतिः संभृतक्रोधभारः कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्ति धन्यं हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्ति धन्यम्. Now let us sing the full sloka slowly. कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्ति धन्यम्. Now again let us repeat the full sloka. कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्ति धन्यम्. And now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्ति धन्यम्. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द गुरुवायूरप्पा चरणम्.